नमो नमः। मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। प्रियांशः छात्राः, भवतां समेषां शास्त्रतृतीयवर्षीयछात्राणाम् अनुरोधेन प्रौढमनोरमायाः मुख्याः ये अंशाः सन्ति, प्रष्टव्याः ये अंशाः सन्ति, तान् अंशान् आदाय वीडियो निर्माणं मया क्रियते। तत्र प्रथमस्तावत् माहेश्वरसूत्रेषु हैवरट् इत्यत्रापि हकारोपदेशः कृतो विद्यते, हल इत्यत्रापि हकारोपदेशः कृतः अस्ति। अतः सर्वे वर्णाः सकृत उपदिष्टाः अयं हकारः द्विरुपदिश्यते किमर्थः इति तावत् महत्वपूर्णः प्रश्नो भवति। तत्र अस्य महत्वपूर्णस्य प्रश्नस्य महत्वपूर्णायाः जिज्ञासायाः उत्तरं वदति श्रीमान् भट्टो जिदीक्षितः यत् हैवरट् इत्यत्र हकारोपदेशस्य प्रयोजनं किं तद् निराकरणाय उच्यते यत् अट अस हस इडग्रहणेषु हकारग्रहणार्थः, अर्थात हैवरट् इत्यत्र हकारोपदेशः अस्मात् कारणात् वर्तते यत् अट प्रत्याहारे हकारः आगच्छेत्, अश प्रत्याहारे हकारः आगच्छेत्, हस प्रत्याहारे हकारः आगच्छेत्, इण प्रत्याहारे हकारः आगच्छेत्। अतः एतेषु प्रत्याहारेषु हकारः आगच्छेत् इति एतदर्थं हैवरट् इत्यत्र हकारोपदेशः कृतो विद्यते। अत्र पुनः जिज्ञासा भवति यत् यदि अट प्रत्याहारे हकारः नागच्छति तर्हि कः दोषः स्यात्? तर्हि उच्यते यदि अट प्रत्याहारे हकारः नागच्छेत् तर्हि अरहेण इत्यत्र ऋत्वं न स्यात्। अरहेण इत्यत्र अर्ह प्रातिपदिकात् टा इत्यस्य स्थाने इनादेशे गुणे अरहेण इत्यस्यां दशायाम् अट् कुप्वाङ् व्यवायेपि इति सूत्रेण अटव्यवायेणत्वं जायते। यदि अट प्रत्याहारे हकारः नागच्छेत्, हैवरट् इत्यत्र हकारोपदेशः यदि न स्यात् तर्हि अट प्रत्याहारे हकारः नागच्छेत्। यदि अट प्रत्याहारे हकारः नागच्छेत् तर्हि अरहेण इत्यत्र अडतरिक्त हकारव्यवधानेन ऋत्वं न स्यात्। अट प्रत्याहारे हकारः आगच्छेत्, तद्व्यवधानेन हकारव्यवधानेन ऋत्वं यथा भवेत् इति एतदर्थं हैवरट् इत्यत्र हकारोपदेशः कृतो विद्यते। इति अट प्रत्याहारे हकारः भवेत् इति हैवरट् इत्यत्र हकारोपदेशस्य एकं प्रयोजनं। द्वितीयं प्रयोजनं हैवरट् इत्यत्र हकारोपदेशस्य किमस्ति? तर्हि अट अस प्रत्याहारे, अस प्रत्याहारे हकारः नागमिष्यति। यदि हैवरट् इत्यत्र हकारोपदेशः न स्यात् तर्हि यथा अट प्रत्याहारे हकारः नागच्छति तद्वत् अश प्रत्याहारेपि हकारः नागच्छेत्। अश प्रत्याहारे यदि हकारः नागच्छेत् तर्हि को दोषः? कस्य रूपस्य सिद्धिः न स्यात्। तर्हि उच्यते यत् देवा हसन्ति। देवा हसन्ति इत्यत्र वाक्यसंस्कारपक्षे देवास धन हसन्ति इत्यस्यां दशायां सस्जुषोरु इत्सूत्रेण ऋत्वं भवति। देवा रु हसन्ति इत्यस्यां दशायां यदि हैवरट् इत्यत्र हकारः वर्तते, हैवरट् इत्यत्र हकारोपदेशः कृतो विद्यते, तर्हि अश प्रत्याहारेपि हकारः आगमिष्यति। यदि अस् प्रत्याहारे हकारः आगमिष्यति तर्हि हसन्ति
इति एतद् घटक हकारे परे असरूप हकारे परे भो भगो अघो पूर्वस्य योषि इति सूत्रेण रोह स्थाने यत्त्वं स्यात् तदानीमेव यत्त्वं भवितुमर्हति। यदि हैवरट् इत्यत्र हकारोपदेशः स्यात् तर्हि अस् प्रत्याहारे हकारः आगमिष्यति। अस् प्रत्याहारे हकारः आगमिष्यति चेत् तर्हि हकार रूपे असि परे रोह स्थाने यत्त्वं जायते। यकारस्य लोपे कृते सति देवा हसन्ति इति इष्टं रूपं सिद्धं भवति। अतः हैवरट् इति हकारोपदेशस्य द्वितीयं प्रयोजनं देवा हसन्ति इति वर्तते। हैवरट् इति हकारोपदेशस्य तृतीयं प्रयोजनं किं? तर्हि अट अस हस हस प्रत्याहारेपि हकारः नागमिष्यति। यदि हैवरट् इत्यत्र हकारोपदेशः न स्यात् तर्हि हर्ष प्रत्याहारे हकारः नागमिष्यति। तर्हि देवो हसति देवस धन हसति। अत्रापि वाक्य संस्कार पक्षे सज्जुसोरु इति सूत्रेण रुत्वं भवति। तथा च यदि हैवरट् इत्यत्र हकारोपदेशः वर्तते तर्हि एव हर्ष प्रत्याहारे हकारः आगमिष्यति। हस् प्रत्याहारे हकारः आगमिष्यति। तर्हि देवो हसति इत्यत्र देव रु हसति इत्यस्यां दशायां रोह स्थाने उत्तम जायते। पुनः अकार उकारयोः स्थाने गुणे कृते सति देवो हसति इति इष्टं रूपं सिद्धं भवति। देवो हसति इति इष्टस्य रूपस्य सिद्धि तदानीमेव भवितुमर्हति यदि हैवरट् इत्यत्र हकारोपदेशः स्यात्। अतः हैवरट् इत्यत्र हकारोपदेशस्य तृतीयं प्रयोजनं वर्तते देवो हसति। हैवरट् इत्यत्र हकारोपदेशस्य चतुर्थं प्रयोजनं किं? तर्हि हैवरट् इत्यत्र हकारोपदेशस्य चतुर्थं प्रयोजनं वर्तते अट अस हस इणग्रहणेषु हकारग्रहणार्थ। अतएव उच्यते इणग्रहणेषु हकारग्रहणार्थ। अर्थात् हैवरट् इत्यत्र हकारोपदेशः यदि स्यात् तर्हि इण प्रत्याहारे हकारः आगच्छेत्। यदि इण प्रत्याहारे हकारः आगच्छेत् तर्हि लिलिहि द्वे इत्यत्र विभाषेटः इति सूत्रेण विकल्पेन ढत्वं स्यात्। विकल्पेन ढत्वं तदानीमेव भवितुमर्हति। लिलिहि द्वे इत्यत्र यदि हैवरट् इत्यत्र हकारोपदेशः स्यात्। हैवरट् इत्यत्र हकारोपदेशः वर्तते अतः इण प्रत्याहारे हकारः आगमिष्यति। तर्हि विभाषेट इति सूत्रेण लिलिहि द्वे इति विकल्पेन ढत्वे कृते सति रूपद्वयं सिद्धं भवति। विभाषेट इति सूत्रस्य कः अर्थः? तर्हि शृण्वन्तु भवन्तः। विभाषेट इति सूत्रस्य अर्थः वर्तते यत् इणन्तः यः धातुः इणन्तात् धातोः परः यः इट तस्मात् परः यः सिद्धं धकारः सिद्धं घटकः धकारः लुङ् संबंधी ज धकारः लिट् संबंधी ज धकारः तस्य स्थाने सिद्धं लुङ् लिटां धकारस्य स्थाने विकल्पेन ढत्वं भवति इति विभाषेट इति सूत्रस्य अर्थः। अर्थात् इडन्तः यदि धातुः भवति तस्मात् इडन्तात् धातोः परः यदि इट प्रत्ययः विहितः अस्ति तर्हि तस्मात् परः सिद्धं धकारः सिद्धं घटकीभूतः धकारः यदि अस्ति तथा लुङ् संबंधी धकारः वर्तते लिट् संबंधी धकारः वर्तते तर्हि विकल्पेन ढत्वं करोति विभाषेट इति सूत्रम्। अत्र भवन्तः पश्यन्तु लिह धातुना लिट् लकारः द्वित्वे अभ्यास कार्ये लिलिह इडागमे लिलिह मध्यम पुरुष बहुवचनस्य विवक्षायां ध्वम एत्वे कृते सति लिलिह द्वे इडागमे कृते सति लिलिह ई द्वे अयं जः धकारः वर्तते द्वे इति जः धकारः वर्तते स लिट् संबंधी धकारः। इदानीं भवन्तः पश्यन्तु लिह धातुः इडन्तः वर्तते तस्मात् परः इट् अपि वर्तते तस्मात् परः लिट् संबंधी धकारः वर्तते अतः विकल्पेन ढत्वं जायते तेन लिलिहि द्वे इति रूपद्वयं सिद्धं भवति। लिलिहि द्वे इति रूपद्वयं तदानीं भवितुम् अर्हति यदि
हैवरट इत्यत्र हकारोपदेशः न स्यात् तर्हि इण प्रत्याहारे हकारः नागच्छेत्। इण प्रत्याहारे यदि हकारः नागच्छेत् लिय धातु इणन्तः न स्यात्। लिय धातु यदि इणन्तः न स्यात् तर्हि विकल्पेन ढत्वमपि न स्यात्। तदानीं लिलिहित्वे इति रूपद्वयमपि सिद्धं भवितुं नार्हति। अतः रूपद्वयम् इष्टं यथा भवेत् इति एतदर्थं हैवरट इति हकारोपदेशः कृतो विद्यते। तर्हि एवम् आहत्य वक्तुं शक्यते यत् अट अस हस इण एतेषु समेषु प्रत्याहारेषु हकारः आगच्छेत् इति एतदर्थं हैवरट इत्यत्र हकारोपदेशः कृतो विद्यते। तेन एतानि रूपाणि यानि मया पाठितानि तानि सर्वाणि अपि इष्टानि रूपाणि सिद्धानि भवन्ति। इदानीं द्वितीयं यत् सूत्रमस्ति तर्हि उच्यते यत् हैवरट इति हकारोपदेश इत्यत्र यदि हकारोपदेशस्य प्रयोजनं वर्तते तर्हि अत्रैव हकारोपदेशः स्यात्। हल इत्यत्र हकारोपदेशः मा भूत्। तर्हि हल इति हकारोपदेशः किमर्थः? चतुर्दशसूत्रे हल इति चतुर्दशसूत्रे हकारोपदेशः किमर्थः कथं कृतो विद्यते अयं हल इति सूत्रे हकारोपदेशः? तदानीम् उच्यते यत् हल इत्यत्रापि हकारोपदेशस्य प्रयोजनं वर्तते। यदि हल इत्यत्र हकारोपदेशः न स्यात् तर्हि बल प्रत्याहारे हकारः न गच्छेत्। बल रल प्रत्याहारे हकारः न गच्छेत्। झल प्रत्याहारे हकारः न गच्छेत्। शल प्रत्याहारे हकारः न गच्छेत्। बल रल झल सलसु हकार ग्रहणार्थ इति अस्मात् कारणादेव श्रीमता भट्टोजी दीक्षितेन लिखितम्। अतः एतेषु बल रल झल सलसु प्रत्याहारेषु हकारः आगच्छेत् इति एतदर्थं हल इत्यत्र हकारोपदेशः कृतो विद्यते। तर्हि हल इत्यत्र हकारोपदेशः एतेषु चतुर्षु प्रत्याहारेषु हकारः भवेत् इति एतदर्थं हकारोपदेशः कृतो विद्यते। तर्हि उच्यते यदि बल प्रत्याहारे हकारः नागच्छेत् तर्हि का हानि? रल प्रत्याहारे हकारः नागच्छेत् तर्हि का हानि? शल प्रत्याहारे हकारः नागच्छेत् तर्हि का हानि? शल प्रत्याहारे यदि हकारः नागच्छेत् तर्हि का हानि? तर्हि उच्यते यदि बल प्रत्याहारे हकारः नागच्छेत् तर्हि रुदिः स्वपिः इत्यत्र बलादिलक्षण इडागमो न स्यात्। रुदिः स्वपिः इत्यत्र इडागमः इष्टो विद्यते। अत्र इडागमः रुदादिभ्यः सार्वधातुके इति सूत्रेण कृतो विद्यते। रुदादिभ्यः सार्वधातुके इति सूत्रस्य अर्थो वर्तते रुदादि गणपठितेभ्यः शब्देभ्यः रुदादि गणपठितेभ्यः धातुभ्यः बलादेः सार्वधातुक परस्य बलादेः सार्वधातुकस्य इडागमो भवति। अर्थात् रुदादि गणपठितः यदि धातुः वर्तते तस्मात् परः यदि बलादि सार्वधातुकः वर्तते तर्हि बलादेः सार्वधातुकस्य इडागमो भवति। तदेव लिखितं यद् रुदादिभ्यः बलादेः सार्वधातुकस्य इडागमः स्यात् इति सर्वत्र तावत् रुदादिभ्यः सार्वधातुके सूत्रस्य अर्थः लिखितो विद्यते। इत्थम् एवम् अवगन्तव्यं यदि रुदादि गणपठिता ये धातवः सन्ति तस्मात् परः बलादि यः सार्वधातुकः तस्य बलादि सार्वधातुकस्य इडागमो भवति। तेन रुदिः स्वपिः इत्यत्र इडागमो भवति। इडागमे सति रुदिः स्वपिः इति इष्टं रूपं भवति। तर्हि पश्यन्तु भवन्तः रुदधातोः लोट् लकारे मध्यम पुरुषस्य एकवचन विवक्षायां शिव प्रत्यये शेरः पिच्चित्तेन हि आदेशे रुद हि इत्यस्यां दशायां रुद धातु अदादिगण पठितः वर्तते। अस्मात् कारणात् शव प्रत्ययस्य अदादिगण पठितत्वेन अधिप्रभृतिभ्यः शप इति सूत्रेण लुक् भवति। तेन रुद हि इत्यस्यां दशायां रुदादिभ्यः सार्वधातुके सूत्रेण रुदादिगणपठितः धातु रुद धातु वर्तते। तस्मात् परः
बलादि सार्वधातुकः हि वर्तते। बलादि सार्वधातुकस्य इडागमे कृते सति आद्यन्तौ टकितौ सूत्रेण आद्यवयवे सति रुदिः स्वपिः एवमेव स्वप धातोः सिप हि तद्वत् लोट लकारस्य मध्यम पुरुषस्य एकवचनस्य रूपमिदं। रुद हि स्वप हि इडागमे कृते सति स्वपिः रुदिः स्वपिः। रुदिः स्वपिः इत्यत्र इडागमः इष्टः वर्तते। अयम् इडागमः तदानीं स्यात् यदा हल इत्यत्र हकारोपदेशः स्यात्। हल इत्यत्र हकारोपदेशः स्यात् तर्हि बल प्रत्याहारे अकार आगच्छेत्। बल प्रत्याहारे अकार आगच्छेत् तर्हि बलादि सार्वधातुकः हि इति बलादि सार्वधातुकः। अतः बलादि सार्वधातुकस्य हि इत्यस्य इडागमे कृते सति रुदिः स्वपिः इति इष्टं रूपं सिद्धं भवति। इति बल प्रत्याहारे हकारः आगच्छेत् तस्य प्रयोजनं मया पाठितम्। इदानीं रल प्रत्याहारे हकारे यदि नागच्छेत् तर्हि कः दोषः? तर्हि उच्यते यदि रल प्रत्याहारे हकारः नागच्छेत् तर्हि रलो व्युपधाद् हलादे संश्च इति एकं सूत्रमस्ति। किं सूत्रमस्ति? रलो व्युपधाद् हलादेः संश्च। रलो व्युपधाद् हलादे संश्च इति सूत्रेण स्नेहित्वा इत्यत्र विकल्पेन कित्वं जायते। पश्यन्तु इदानीं स्नेह धातु अक्त्वा प्रत्यये स्नेह अक्त्वा इडागमे कृते सति स्नेह ईत्वा इत्यस्यां दशायां रूपद्वयम् इष्टं वर्तते। स्नेहित्वा स्नेहित्वा। यदि कित्वं स्यात् तर्हि किनिच्चैत्रेण गुणनिषेधः स्यात्। गुणनिषेधः स्यात् तर्हि गुणः न स्यात्। स्नेहित्वा तदानीं रूपं भवेत्। और यदि कित्वं विकल्पेन रलो व्युपधाद् हलादे संश्च सूत्रेण विकल्पेन कित्वं विधीयते। यदि कित्वं विकल्पेन भवति कित्वं न स्यात् अक्त्वा इत्यस्य तर्हि अत्र गुणे कृते सति कित्वं नास्ति। कित्वं नास्ति चेत् तर्हि गुणो पुगन्त लघु पदस्य च सूत्रेण गुणो भविष्यति। गुणे कृते सति स्नेहित्वा इति इष्टं रूपं भवति। अतः रूपद्वयमपि इष्टं वर्तते। स्नेहित्वा इति गुणाभाव विशिष्टमपि रूपं शुद्धमस्ति। अथ च स्नेहित्वा इति गुण विशिष्टमपि रूपं शुद्धमस्ति। रलो व्युपधाद् हलादे संश्च सूत्रेण विकल्पेन कित्वं भवति। अस्मात् कारणात् स्नेहित्वा इति रूपद्वयं भवति। यदि हल इत्यत्र हकारोपदेशः वर्तते तर्हि एव रल प्रत्याहारे हकारः आगमिष्यति। रल प्रत्याहारे हकारः आगमिष्यति तर्हि स्नेह धातु रलन्तो भविष्यति। स्नेह धातु रलन्तो भविष्यति तर्हि रलो व्युपधाद् हलादे संश्च इति सूत्रेण विकल्पेन कित्वं जायते। विकल्पेन कित्वं तर्हि पक्षे गुणनिषेधः तथा च यदि कित्वं नास्ति तर्हि गुणः। गुणे कृते सति स्नेहित्वा। अतः स्नेहित्वा इति रूपद्वयं भवेत्। रल प्रत्याहारे हकारः आगच्छेत् इति एतदर्थं हल इत्यत्र हकारोपदेशः कृतो विद्यते। अथ च बल रल झल इदानीम् उच्यते कि तृतीयं प्रयोजनं किं? हल प्रत्याहारे हकारोपदेशस्य तृतीयं प्रयोजनं किं? तर्हि झल प्रत्याहारे हकारः आगच्छेत्। झल प्रत्याहारे हकारः आगच्छेत् इति एतदर्थं हल इत्यत्र हकारोपदेशः कृतो विद्यते। हल इत्यत्र हकारोपदेशः वर्तते अतएव झल प्रत्याहारे हकारः आगच्छति। यदि केवलं हैवरट् इत्यत्र हकारोपदेशः स्यात् हल इत्यत्र हकारोपदेशः न स्यात् तर्हि झल प्रत्याहारे हकारः नागच्छेत्। झल प्रत्याहारे हकारः नागच्छेत् चेत् झलो झलि इति सूत्रेण सकारस्य लोपोपि न स्यात्।
अदाग्धाम इत्यत्र। अदाग्धाम इत्यत्र अ दा लुङ्लकारस्य अदाग्धाम इति लुङ्लकारस्य रूपम्। दह धातोः लुङ्लकारस्य अदाग्धाम इति रूपम्। अडागमे अ दह वृद्धौ सत्यां दाह अ दाह स तस् स्थाने तस्तस्मिपां ताम तन्ताम इत्यनेन ताम आदेशे अ दह स सिजागमे चिले स्थाने सिजादेशे कृते सति अ दह स ताम इत्यस्यां दशायां वृद्धौ च सत्यां अ दाह स ताम इत्यस्यां अवस्थायां झलो झलित सूत्रेण सकारस्य सिचः लोपो भवति। जतो हि अयं हकारः इदानीं झल् प्रत्याहारे आगच्छति। झलो झलित सूत्रस्य अर्थः वर्तते झलः परः जः सकारः तस्य लोपो भवति झलि परे। तर्हि झलि अत्र झलि परे कः अस्ति ताम घटकः तकारः। झल् प्रत्याहारे कः आगतः झल् प्रत्याहारे कार इदानीम् आगतः यतो हि हल इत्यत्र हकारोपदेशः कृतो विद्यते। अतः झल् प्रत्याहारे हकारः आगतः। झल् प्रत्याहारे हकार आगतः तर्हि ताम घटकीभूतः तकारे परे झलो झलित सूत्रेण सकारस्य लोपे कृते सति दादः धातुर् घ इति सूत्रेण घत्वे कृते सन्धौ च कृते घत्वे कृते सति अदाग जस्त्वे कृते सति अदाग्धाम झकस्ततोर्धोदय सूत्रेण धत्वमपि जायते तकारस्य ताम घटकीभूतस्य तकारस्य झकस्ततोर्धोदय सूत्रेण धत्वे कृते सति अदाग्धाम इति रूपं सिद्धं भवति। अदाग्धाम इति रूपं तदानीं भवितुमर्हति यदा जल प्रत्याहारे अकारः आगच्छेत् तर्हि एव झलो झलित सूत्रेण सकारस्य लोपः स्यात्। झलो झलित सूत्रेण सकारस्य लोपः स्यात् तदानीमेव भवितुमर्हति यदि झल् प्रत्याहारे हकारः आगच्छेत्। झल् प्रत्याहारे हकारः तदानीम् आगमिष्यति यदि हल इत्यत्र हकारोपदेशः कृतो स्यात्। अतः अदाग्धाम् इति इष्टं रूपं यथा भवेत् इति एतदर्थं हल इति हकारोपदेशः कृतो विद्यते इति अदाग्धाम् इति तृतीयं प्रयोजनं। तृतीयम् उदाहरणं बल रल जल सलसु हकारग्रहणार्थ। चतुर्थं प्रयोजनं किं तर्हि हल इत्यत्र हकारोपदेशः कृतो विद्यते अस्माद् कारणादेव शल प्रत्याहारेपि हकारः आगच्छति। शल प्रत्याहारे हकारः तदानीम् आगमिष्यति यदि हल इत्यत्र हकारोपदेशः स्यात्। यदि केवलं हयवरट् इत्यत्र हकारोपदेशः स्यात् हल इति हकारोपदेशः न स्यात् तर्हि शल प्रत्याहारे हकारः नागच्छेत्। सल प्रत्याहारे हकारः नागच्छेत् तर्हि अलिक्षत् इत्यत्र सल इगुपधात् दणितक् स इत्सूत्रेण अक्स प्रत्ययो न स्यात्। चिलेः स्थाने अक्स प्रत्ययो भवति। अलिक्षत् इति रूपं लिय धातोः लूलकारे परस्मैपदस्य प्रथमपुरुषस्य एकवचन विवक्षायां तीव्रप्रत्यये पकारस्य लोपे तस्य इति इकारलोपे अडागमे अलिह त इत्यस्यां दतायां तिंशित् सार्धात्मकं सार्धातु संज्ञा कर्तरि सप् इत्यनेन सप प्रत्यये प्राप्ते तं प्रबाद्य चिलि लुङ् इत्यनेन चिलि प्रत्यये चिले सिच् इत्यनेन सिजादेशः प्राप्ते तं प्रबाद्य सल इगुपधात् दणितक् स इत्सूत्रेण अक्स प्रत्ययो जायते। अक्स प्रत्ययो भवति अतएव अलिक्षत् इति रूपं सिद्धं भवति। अलिक्षत् इति रूपम् इष्टं रूपं तदानीमेव स्यात् यदि अक्स प्रत्ययो स्यात्। अक्स प्रत्ययः तदानीं भवितुमर्हति यदि सल प्रत्याहारे हकारः आगच्छेत्। यतो हि लिय धातुः सलन्तः तदानीमेव स्यात्। यदि लिय धातुः सलन्तः तदानीं स्यात् यदि सल प्रत्याहारे हकारः आगच्छेत्। सल प्रत्याहारे हकारः तदानीम् आगमिष्यति यदि हल इत्यत्र हकारोपदेशः स्यात्। अतः अलिक्षत् इति इष्टस्य रूपस्य सिद्धिर्भवेत् इति एतदर्थं हल इति हकारोपदेशः कृतो विद्यते। अतः हल
इति हकारोपदेशस्यापि प्रयोजनं वर्तते। एवं आहत्य इदं वक्तुं शक्यते यत् हैवरट् इत्यत्रापि हकारोपदेशस्य प्रयोजनं वर्तते। हैवरट् इत्यत्र हकारोपदेशस्य प्रयोजनं अट अस हस इनग्रहणेषु हकारग्रहणार्थ तेन अरहेण अडप्यवायि भिन्नत्वं जायते। अस देवाः सन्ति इत्यत्र भो भगो गो पूर्वस्य जोषि इत्सूत्रेण रो यत्वं भवति। अट अस हस देव हसति इत्यत्र हस्य इति सूत्रेण उत्वं भवति। तेन देव हसति इति इष्टं रूपं स्यात्। देव हसति अट अस हस इन ग्रहणेषु हकारग्रहणार्थ इन प्रत्याहारे विभासेट सेट इत्सूत्रेण विकल्पेन ढत्वं तदानीमेव भवितुमर्हति यदि हैवरट् इत्यत्र हकारोपदेशः स्यात्। लिलिः द्वे इत्यत्र विकल्पेन धत्वं विभासेट इत्सूत्रेण विकल्पेन धत्वं तदानीमेव भवितुमर्हति यदि हैवरट् इत्यत्र हकारोपदेशः स्यात्। अट अस हस इन ग्रहणेषु हकारग्रहणार्थः हैवरट् इत्यत्र हकारोपदेशः कृतो विद्यते। एवमेव हल इत्यत्र हकारोपदेशः किमर्थः? हल इत्यत्र हकारोपदेशः बल रल झल सलचु हकारग्रहणार्थः। बल प्रत्याहारे हकारस्य प्रयोजनस्य किम् उदाहरणं? रुदि स्वपि इत्यत्र रुदादिभ्यः सावधातुके सूत्रेण बलादिलक्षणं इति जायते। स्नेहित्वा स्नेहित्वा इत्यत्र ललोपि बुधादलादेशंश्च इति सूत्रेण विकल्पेन कित्वं जायते। अदाग्धाम इति सूत्रेण झलो झलि सूत्रेण सकार सिच लोपो जायते। तेन दाग्धाम इति रूपस्य सिद्धिर्भवति। अलिक्षति इत्यत्र सलिगुपधार् दणितक्ष इति सूत्रेण अक्ष प्रत्ययो भवति। तेन अलिक्षति इति इष्टं रूपं सिद्धं भवति। अतः हल इत्यत्रापि हकारोपदेशस्य प्रयोजनं वर्तते। हैवरट् इत्यत्रापि हकारोपदेशस्य प्रयोजनं वर्तते। अतएव माहेश्वरसूत्रेषु हकारोदयोपदेशः कृतो विद्यते। हकारस्य उपदेशः वारद्वयं तावत् हकारस्य उपदेशः कृतो विद्यते इति सम्। ओम सेव कैसे करेंगे?